ॐ नमो भगवते वासुदेवाय। ॐ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ॐ श्रीपरमात्मने नमः। अथ श्रीविष्णुसहस्रनामस्तोत्रम्। ॐ यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानां मादिभूताय भूरिते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कर्मचन्तः प्राप्नुयुर्मानवः शुभं। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्मसंसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन्नमस्यं च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नामसहस्रं मे शृणु पापभयापहं। यानि नामानि गौडानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः। नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वशिवः स्थाणुर्भूतादिर्निधिरव्ययः शम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। स्वयंभुः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनोत्वष्टा स्तविष्टः स्थविरो ध्रुवः। अग्राह्य शाश्वतः कृष्णो लोहिताक्ष प्रतरदनः प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम्। ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्ष कृतज्ञ कृतिरात्मवान्। सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपिरयेयात्मा सर्वयोगविनिःश्रितः वसुर्वसो मनः सत्यः समात्मा संमितः समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिस्रवः अमृतः शाश्वतः स्थाणुर्वरारोहो महातपः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्द्रंष्टश्चतुर्भुजः
भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर् जगदादिजः अनगो विजयो निर्जेतः विश्वयोनि पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघ सुजिरोर्जितः अतीन्द्रसङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान्नमेयात्मा महादृधृक् महेश्वासो मही भरता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपः पद्मनाभः प्रजापतिः अमृत्युः सर्वदिक् सिंह संधाता संधिमान् स्थिरः अजो दुर्मर्षण शास्तः विश्रुतात्मा सुरारिः गुरुर्गुरुत्तमो धाम सत्य सत्य पराक्रमः निमिषो निमिष स्रग्वी वाचस्पतिरुदारधिः अग्रणिर्ग्रामणी श्रीमान् न्यायनेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनोर्निवृतात्मा संवृतः संप्रमर्दनः आवर्तनो निवृतात्मा संवृत संप्रमर्दनः अह संवर्तको बह्निरनीलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वदृक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुर्जन्नु नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्टकृच्छुचिः सिद्धार्थ सिद्धसंकल्प सिद्धिद सिद्धिसाधनः वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुबुधो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपशिविष्टप्रकाशनः ओजस् तेजोद्युतिधरः प्रकाशात्मा प्रतापनः रिद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानुशशबिन्दु सुरेश्वरः औषधं जगतः सेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पावनः पावनो नलः कामः कामकृत्कान्तः कामप्रदः प्रभुः युगादिकृद्युगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्टेष्ट शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणदो बसवानुजः अपां निधिरधिष्ठानमप्रमत्तप्रतिष्ठितः स्कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेव पुरन्दरः अशोकस्तारणस्तारशूरशौरिजनेश्वरः अनुकूलसदावर्त पद्मीपद्मनिवीक्षणः पद्मनाभो रविन्दाक्ष पद्मगर्भः स्वरीरभित् महर्दिर्दुवृद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमा समयज्ञो हविर्हरि सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः वीक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानमितासनः उद्धवच्छुवणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुह व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परमस्पष्टतुष्टपुष्टः सुवीक्षणः रामो विराम विरजो मार्गो नेयो नयोनयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणदः प्रणवः पृथु हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरथो हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरथोक्षजः ऋतुसुदर्शन काल परमेष्टि परिग्रह उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिण विस्तारः स्थावरस्थाणो प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधन अनेर्मृणस्तविष्टो भूर्धर्मः यूपो महामखः नक्षत्रनिर्नक्षत्री क्षमः क्षामसमीहनः यज्ञयुज्यो महेज्यश्च क्रतुसत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रतः सुमुखः सूक्ष्म सुघोष सुखदः सुहृद् मनोहरो जितक्रोधो वीरबाहुर्विदारण स्वापनस्ववशो व्यापी नैकात्मा नैककर्मकृत्
वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वर धर्मगुप्तधर्मकृद्धर्मी सदसक्षरमक्षरम् अभिज्ञातसहस्रांशुर्विधाता कृतलक्षणः गवस्तिनेमि सत्त्वस्त सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवीशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीराभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो मृतपः पुरजित् पुरुषोत्तमः विनयो जयः सत्यसन्धो दासारः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्बोरिदीननन्तात्मा महोदधिशयोऽन्तकः अजो महार्ह स्वभाव्यो जितः मित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मत्रिविक्रमः महर्षिकपिलाचार्यः कृतज्ञो मेदिनीपति त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदः स्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनः भगवान् भगः नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुदन्वाखण्डपरशुरदारुणो द्रविणः प्रदः दिविस्पृक्सर्वदृग्व्यासो वाचस्पतिरयोनिजः त्रिशा महासामग साम निर्वाणं भेषजं विशक संन्यास कृच्छमः शान्तो निष्ठा शान्तिः परायणं शुभांग शान्तिधक स्रष्टा कुमुद कुवलेशय गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मः संक्षिप्ताक्षेमकृच्छिवः श्रीवत्सवक्ष्य श्रीवास श्रीपति श्रीमताम्बरः श्रीद श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः स्वक्ष स्वङ्गसतानन्दो नन्दिर्ज्योतिगणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्नसंशयः उदीर्ण सर्वतश्चक्षुरनीश शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मान्नर्चितः कुम्भो विशुदात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रद्युम्नो मितविक्रमः कालनेमिनिहा वीर शौरी सूरजनेश्वर त्रिलोकात्मा त्रिलोकेश केशव केशिहा हरि कामदेव कामपाल कामी कान्तः कृतागमः अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणः प्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाकर्तुर्महायज्वा महायज्ञो महाहवि स्तभ्यः स्तवप्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णपुरैता पुण्यः पुण्यकीर्तिरनामयः मनोजावस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गति सत्कृति सत्ता सद्बुद्धि सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवास सुयामुनः भूतावासो वासुदेवः सर्वासु निलयोन्नलः दर्पः दर्पदो दृप्तो दुर्धरो थापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिशताननः एको नैकसवककिं यत्तत्पदमनुत्तमम् लोकमन्दिरलोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमांगो वरांगश्चन्दनांगदी विरहाभिशमशून्यो धृताशिरचलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधाः मेधजो धन्य सत्यमेधाधराधरः तेजो वृषो द्युतिधरः सर्वशस्त्रवृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिर्चतुर्बाहुश्चतुर्व्यूह चतुर्गति चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धन इंद्रकर्मा महाकर्मा कृतकर्मा कृतागम उद्धवः सुंदरः सुन्दो रत्ननाभसुलोचन अर्को वाजसन श्रृंगी जयंत सर्वविजयी सुवर्ण बिंदुरक्षोभ्य सर्ववागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधि कुमुद कुंदर कुंद पर्जन्य पावनो नीलः अमृतासो मृतवपु सर्वज्ञ सर्वतोमुख शूलभ सुव्रत सिद्ध शत्रुजित् शत्रुतापनः न्यग्रोदोदुम्बरो स्वत्थश्चाणुरान्ध्रनिषूदनः सहस्रार्ची सप्तजिह्वः सप्तैधा सप्तवाहनः अमूर्ति
रणगोचिन्त्यो भयकृद्भयनाशनः अणुर्बृहत्कृशः स्थूलो गुणभृन्निर्गुणो महान् अधृतस्वधृतस्वास्यः प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगी स सर्वकामद आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दम अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्य सत्यधर्मपरायणः अभिप्रायप्रियार्होर्ह प्रियकृत्प्रीतिवर्धनः विहायस गतिर्ज्योतिः सुरुचिर्हुतभुग्विभुः रविर्विलोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्वीणः सदामर्षि लोकाधिष्ठानमद्भुतः सनात् सनातनतमः कपिलः कपिरप्ययः स्वस्तिद स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः आरौद्रः कुण्डली चक्री विक्रमयोर्जितशासनः शब्दातिगः शब्दशः शिशिरः सर्वरिक्करः अक्रूरपेशलो दक्षो दक्षिणः क्षमीडाम्बरः विद्वत्तमो वीतवयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः विरहारक्षणः सन्तो जीवन पर्यवस्थितः अनन्तः रूपोऽनन्तश्रीर्जितः मन्युर्भयापः चतुरस्त्रो गभीरात्मा विदिशो दिशो दिशः अनादिर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वविदेकात्मा जन्ममृत्युजरातिगः भूर्भुवः स्वस्तरोस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभीद्यज्ञकृद्यज्ञी यज्ञभुग् यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यमन्नमन्नादयेव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा क्षितीशः पापनाशनः शङ्खवृन्नन्दकी चक्री सारङ्गधन्वा गदाधर रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नमः इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितं य इदं शृणुयात् नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमूत्रे च मानवः वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् क्षुद्रसुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामनावाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजां भक्तिमान्यः सदुत्थाय श्रुतिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यश प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगद्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्नापद दुर्गान्यतितरत्याशु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायण सर्वपापविशुद्धात्मा याति ब्रह्मसनातनं न वासुदेवभक्तानाम् अशुभं विद्यते क्वचित् जन्ममृत्युजराव्याधिभयं नैवोपजायते इमं स्तवमदीयान् श्रद्धाभक्तिसमन्वितः युजेतात्मसुखक्षान्ति श्रीदिति स्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौषचन्द्रार्कनक्षत्राखं दिशो भूर्महोदधिः वासुदेवस्य वीर्येण वृद्धृतानि महात्मनः ससुरासुरगन्धर्वं स यक्षोरगराक्षसम् जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजोबलं धृतिः वासुदेवात्मकान्याहुः छित्रं छित्रज्ञ एव च सर्वागमानमाचारः प्रथमं परिकल्पते आचारः प्रभवो धर्मो धर्मस्य प्रवृच्युतः ऋषयो पितरो देवा महाभूतानि धातवः
जङ्गमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानम् एतत्सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथक् भूतान्यनेकशः त्रिंलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभोगव्ययः इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं पठेद्यैच्छत् पुरुषः श्रेय प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रवाप्ययं भजन्ति ये पुष्पराक्षं न मे यान्ति पराभवम् ॐ तत्सदिति श्रीमहाभारते शतसाहस्र्यां संहितायां वैयासिक्याः मानुशासनिके पर्वणि भीष्मयुधिष्ठिरसंवादे श्रीविष्णुर्दिव्यसहस्रनामस्तोत्रम् हरि ओम तत्सत्। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः।